अथ चाक्षुषोपनिषद ॐ अस्याचाक्षुषीविद्यायाः अहिर्बुज्ञ गायत्री छन्दः सूर्यो देवता चक्षुरोगनिवृत्तये जपे विनियोगः ॐ चक्षुश्चक्षुश्चक्षुः चक्षु, तेजः स्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् शमय शमय मम जातरूपं तेजो दर्शय यथाहम् नशां तथा कल्पय कल्पय कल कल्याणं कुरु कुरु मम पूर्वजन्मोपार्जितानि चक्षुः प्रतिरोधक दुष्कृतानि सर्वाणि निर्मूलय निर्मूलय ॐ नमः चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमः करुणाकराय मृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्यायाक्षितेजसे नमः खेचराय नमः महते नमः रजसे नमः तपसे नमः असतो मां सद्गमय तंसो मां ज्योतिर्गमय मृत्योर्मामृतगमय उष्णो भगवान् शुचिरूपः हंसो भगवान् शुचिरप्रतिरूपः य इमां चक्षुष्मति विद्यां ब्राह्मणो नित्यमधीते न तस्य अक्षिरोगो भवति न तस्य कुले अन्धो भवति अष्टो ब्रह्मणान् ग्राहित्वा भवति विश्वरूपं घृणिञ्जातवेदशे हिरण्यमयं पुरुषं ज्योतिरूपं तपतं सहस्ररश्मिः शतधावर्तमानः पुरप्रजानां मुदत्येषु सूर्यः ओम नमो भगवते आदित्याय अक्षितेजसे अहो वाहिनी वाहिनी स्वाहा ओम नमो भगवते आदित्याय सूर्याय याहो वहिनी हो वाहिनी स्वाहा